శ్రీమాత్రే నమః. దేవీనారాయణ్యం దశకం 26. రాజా పురాసీత్ సురథాభిధానః స్వారోచిషే చైత్రకులావతంసః మన్వంతరే సత్యరతోవధాన్యః సమ్యక్ ప్రజాపాలనమాత్రనిష్టః వీరోऽపి దైవాత్ సమరే సకోలా విధ్వంసిభిః శత్రుబలైర్జితः సన్ त्यक्त्वा स्वराज्यं वनमेत्य शान्तं सुमेधसं प्राप मुनिं शरण्यं तपोवनं निर्भयमावसन्दृच्छायाश्रितः शीतलवातपृक्तः स एकदा राज्यगृहादिचिन्तापर्याकुलः कञ्चिदपश्यदार्तं राजा तमूचे सुरथोऽस्मि नाम्ना जितोरिभिर्भ्रष्टविभूतिजालः गृहादिचिन्तामदितान्तरङ्गः कुतोऽसि कस्त्वं वद मां समस्तम् श्रुत्वेति स प्रत्यवदत्समाधिनामास्मि वैश्यो हृतसर्ववित्तः पत्नीसुताद्यः स्वगृहन्निरस्तः अपि सोत्कण्ठमिमां स्मरामि अनेन साकं सुरथो विनीतः मुनिं प्रणम्याह समाधिनामा गृहन्निरस्तोऽपि गृहादिचिन्तां करोति सोत्कण्ठमयं महर्षे ब्रह्मैव सत्यं परमद्वितीयं मिथ्या जगत्सर्वमिदं च जाने तथापि मां बाधत एव राज्यगृहादिचिन्ता वद तस्य हेतुम् ऊचे तपस्वी शृणु भूपमाया सर्वस्य हेतुः स गुणा सा बन्धं च मोक्षं च करोति सैव सर्वेऽपि मायावसगा भवन्ति ज्ञानं हरेरस्ति विदेश्च किन्तु क्वचित् कदाचिन्मिलितौ मिधस्तौ विमोहितौ कस्त्वमरेणुकस्त्वम् एवं विवादं किल चक्रतु स्म ज्ञानं द्विदैकं तपरोक्षमन्यत् परोक्षमप्येतदवेहि राजन् आद्यं महेशः कृपया विरक्त्या भक्त्या महत्सङ्गमतश्च लभ्यम् आये तदाप्नोति स सर्वमुक्तो द्वेषश्च रागश्च न तस्य भूपा ज्ञानं द्वितीयं खलु शास्त्रवाक्यविचारतो बुद्धिमतैव लभ्यम् क्षमादिहीनो न च शास्त्रवाक्यविचारमात्रेण विमुक्तिमेति देव्यः कटाक्षैर्लभते च भुक्तिं मुक्तिं च सा केवलभक्तिगम्या सम्पूज्यतां साकमनेन दुर्गां कृत्वा प्रसन्नां स्वहितं लभस्व श्रुत्वा मुनिर्वाक्यमुभौ महेशी त्वां पूजयामासथुरिद्धभक्त्या वर्षद्वयान्ते भवतीं समीक्ष्य स्वप्ने सतोषौ अपितौ अतृप्तौ दिदृक्षया जाग्रति चापि भक्तौ अचेरतुर्ध्वौ कठिनव्रतानि वर्षत्रयान्ते सुमुखी प्रसन्नां वीक्ष्यथौ तुष्टुवतुः प्रवृष्टौ दैवात् समाधिस्त्वदनुग्रहेण लब्ध्वा परं ज्ञानमवाप मुक्तिम् भोगाविरक्तः सुरधस्तु शीघ्रं निष्कण्ठकं राज्यमवाप भूयः मन्वन्तरे भूपतिरष्टमे सावर्णिनामा च मनुर्बभूव त्वां भुक्तिकामाय ददासि भोगं मुमुक्षवे संसृतिमोचनं च किञ्चिन्न वृच्छामि परं विमूढो नमामि ते पादसरोजयुग्मं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणी नमोऽस्तु ते। जय आदिपराशक्ति की जय। ओम श्रीमात्रे नमः। जय कामाक्षी। ओम श्रीमात्रे नमः।